ಇಲ್ಲ அந்த ரெக்கார்ட் அனுப்பினேன். ஓம் ஹ்ரீம் ऋषिर्वाच पंचमोऽध्याय अस्य श्री उत्तमचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः जीवाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं श्री महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। चरित्रपाठे विनियोगः। घण्टाशूलहलानि शङ्खमसुदे चक्रं धनुस्सायकम् हस्ताब्जैर्दधतीं धनान्तविलसते शीतां सुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतामहाम् पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् आधारभूतामहा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ओं क्रीं ऋषिर्वाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् तावेव सूर्यतां तद्विधि तावेव तद्वत् तावेव सूर्यतां तद्वत् अधिकारं तथैन्दवम् कुबेरमथयाम्यञ्च चक्राते वरुणस्य च तावेव पवनर्चिञ्च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः हृताधिकारास्त्रिदशाः ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मर्यन्त्यपराजितान् तयास्माकं वरो दत्तः यथा वत्सु स्मृताखिला भवतां नाशयिष्यामि तत्क्षणा परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मस्तत्र ततो देवीं विष्णुमाजां प्रतुष्टुभुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम् रौद्रायै नमो नित्यायै गौरीधात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः
कल्याण्यै प्रणतामृध्यै वृद्ध्यै प्रणतावृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः कूर्मो नमो नमः नैरत्यै भूभृतां लक्ष्म्यै शर्वाण्येते नमो नमः दुर्गायै दुर्गपालायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुराजेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता सुलभु नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु लज्जारूपेण संस्थिता या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता या देवी सर्वभूतेषु दयारूपेण संस्थिता या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता या देवी सर्वभूतेषु मातृरूपेण संस्थिता या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता
या देवी इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः। क्षितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वम् अभीष्टसंशयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राणि अभिहन्तु चापदः या साम्प्रतं चोद्धतदैत्य तापितैः अस्माभिरीशान च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदः भक्तिविनम्रमूर्तिभिः। ऋषिर्वाच एवं स्तवाभियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याजयोतो ये तयो जाह्नव्या नृपनन्दना सा ब्रवीत्तान् सुरान् सुद्युः भवद्भिः सूयतेऽत्र का शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिवा स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेते समरे निशुम्भेन पराजितैः शरीरकोशाद्यस्तस्याः पार्वत्या निःसृताम्बिका कौशिकेति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतां यान्तो कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् नैव तादृक्वचिद्रूपम् दृष्टं केनचिदुत्तमम् ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र
सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति। यानि रत्नानि मयः गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते ग्रहे। ऐरावतः समानीतः गजरत्नं पुरन्दराते पारिजाततरुश्चाजं तथैवोच्चेष्टवाहजः ततो तथैवोच्चैश्रवाहजः विमानं हंससंयुक्तम् एतत्तिष्ठति तेऽङ्गणे रत्नभूतमिह आनीतम् यदासीद्वेदसोद्भुतम् निधिरेष महापद्मः समानीतो धनैश्वरात् किञ्जल्गिनीं ददौ चाब्धिः मालामम्लानपङ्कजाम् क्षत्रन्ते वारुणङ्गेः काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरः यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वया हृता पाशः सलिलराज्यस्य भ्रातुस्तव परिग्रहे निशुम्भश्चाब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यम् अग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते। ऋषिर्वाच स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिर्वाच निशम्येति तव च शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवम् दूतं देव्या महासुरः इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाव्येति सम्प्रीत्या तथा कार्यं त्वया लघु। स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने तां च देवी ततः प्राह श्लक्ष्णं मधुरया गिरा। दूत उवाच देवि दैत्येश्वरः शुम्भः त्रैलोक्ये परमेश्वरः भूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः। अव्याहताज्ञः सर्वासु
यः सदा देवयोनिषु निर्जताखिलदैत्यारिः स यदा शृणुष्व तत् मम त्रैलोक्यमखिलम् मम देवावशानुगाः यज्ञभागानहं सर्वान् उपश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृतं देवेन्द्रवाहनम् क्षीरोदमथनोद्भूतम् अश्वरत्नं ममामरैः उच्चैः शवससंज्ञं तत् प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयम् मां वा ममानुजं वापि सात्वमस्मनुपागच्छ यतो रत्नभुजो वयम् मां वा ममानुजं वापि निशुम्भमुरुविक्रमम् भजत्वं चञ्चलापाङ्गी रत्नभूतासि वै यतः परमैश्वर्यमधुरम् प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिर्वाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा ययेदं दार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित्त्वयोदितम् त्रैलोक्याधिपतिः शुम्भः निशुम्भश्चापि तादृशः किं तत्र यत्प्रतिज्ञातम् मिथ्या तत्क्रियते कथम् श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जगति सङ्ग्रामे यो मे दर्पं भविष्यति व्यपोह्यति व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महाबलः मां जित्वा किं चिरेणात्र
पाणिं गृह्णातु मे लघु। सूत उवाच अवलिप्त्वासि मयिव त्वं देवि ब्रूहि ममाग्रतः। त्रैलोक्येकः पुमां तिष्ठेत् अग्रे शुम्भनिशुम्भयोः। अन्येषामपि दैत्यानां सर्वे देवानवैयुधी। तिष्ठन्ति सम्मुखे देवी किं पुनस्त्रीत्वमेकिका। इन्द्राद्याः सकला देवाः तस्थुर्येषां न संयुगे। शुम्भादीनां कथं तेषां स्त्रीप्रजास्यसि सम्मुखम्। सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः। केशाकर्षणनिर्धूता गौरवामागमिष्यसि। देव्युवाच एवमेतद्बली शुम्भः निशुम्भश्चापि तादृशः। किं करोमि प्रतिज्ञा मे यदनादूचिता पुरा। सत्वं गच्छ मयोक्तं ते மயி இருக்கா மயோக்தம் தே இருக்கு பரவாயில்ல ரெண்டு பாட்டும் ஒரே பாட்டும் தான் யதே தத் சர்வமாத்ருதः ததா சக்ஷ்மா சுரேந்திராய स च युक्तं करोतु यत् स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये देव्या दूतसंवादो नाम पञ्चमोऽध्यायः। जगदम्बार्पणमस्तु। ॐ